अथ श्री काली ध्यानम्। कराल वदनाम घोराम मुक्त केशम चतुर्भुजाम कालिकाम दक्षिणाम दिव्याम मुंडमाला विभूषिताम सद्यच्छिन्न शिरः खंग वामाधोर्वकराम भुजाम अभयम वरदं चैव दक्षिणाधोर्व पाणिकाम महामेघ प्रभाम श्यामाम तथा चैव दिगंबरीम कंठावसक्त मुंडालिकल धृधिर्चरचिताम कर्णावतंसनानीत शवयुग्म भयानकाम घोरदंश्राकराल्यास्यां पीनोन्नतपयोधराम शवानाम करसंघातैः कृतकाञ्चिं हसन्मुखीम् श्रीकच्छटागलद्रक्तधारा विस्फुरिताननां घोररावां महारौद्रीं श्मशानालयवासिनीम् बालार्कमण्डलाकारलोचनत्रितयान्विताम् दन्तुरां दक्षिणव्यापी मुक्तालम्बिकचोचयाम् शवरूप महादेव हृदयोपरि संस्थिताम् शिवाभिर्घोररावाभिश्चतुर्दिक्षो समन्विताम् महाकालेन च समं विपरीतरतातुराम् सुखप्रसन्नवदनाम् स्मेराननसरोरुहाम् क्रीं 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 ह्रीं ह्रीं ह्रूं ह्रूं दक्षिणे कालिके क्रीं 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 ह्रीं ह्रीं ह्रूं ह्रूं स्वाहा। कराल वदनाम घोराम मुक्त केशम चतुर्भुजाम कालिकाम दक्षिणाम दिव्याम मुंडमाला विभूषिताम सद्यच्छिन्न शिरः खंग वामाधोर्वकराम भुजाम अभयम वरदं चैव दक्षिणाधोर्व पाणिकाम महामेघ प्रभाम श्यामाम तथा चैव दिगंबरीम कंठावसक्त मुंडालिकल धृधिर्चरचिताम कर्णावतंसनानीत शवयुग्म भयानकाम घोरदंश्राकराल्यास्यां पीनोन्नतपयोधराम शवानाम करसंघातैः कृतकाञ्चिं हसन्मुखीम् श्रीकच्छटागलद्रक्तधारा विस्फुरिताननां घोररावां महारौद्रीं श्मशानालयवासिनीम् बालार्कमण्डलाकारलोचनत्रितयान्विताम् दन्तुरां दक्षिणव्यापी मुक्तालम्बिकचोचयाम् शवरूप महादेव हृदयोपरि संस्थिताम् शिवाभिर्घोररावाभिश्चतुर्दिक्षो समन्विताम् महाकालेन च समं विपरीतरतातुराम् सुखप्रसन्नवदनाम् स्मेरानन सरोरुहां क्रीं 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 ह्रीं ह्रीं ह्रूं ह्रूं दक्षिणे कालिके क्रीं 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 ह्रीं ह्रीं ह्रूं ह्रूं स्वाहा। कराल वदनाम घोराम मुक्त केशम चतुर्भुजाम कालिकाम दक्षिणाम दिव्याम मुंडमाला विभूषिताम सद्यच्छिन्न शिरः खंग वामाधोर्वकराम भुजाम अभयम वरदं चैव दक्षिणाधोर्व पाणिकाम महामेघ प्रभाम श्यामाम तथा चैव दिगंबरीम कंठावसक्त मुंडालिकल धृधिर्चरचिताम कर्णावतंसनानीत शवयुग्म भयानकाम घोरदंश्राकराल्यास्यां पीनोन्नतपयोधराम शवानाम करसंघातैः कृतकाञ्चिं हसन्मुखीम् श्रीकच्छटागलद्रक्तधारा विस्फुरिताननां घोररावां महारौद्रीं श्मशानालयवासिनीम् बालार्कमण्डलाकारलोचनत्रितयान्विताम् दन्तुरां दक्षिणव्यापी मुक्तालम्बिकचोचयाम् शवरूप महादेव हृदयोपरि संस्थिताम् शिवाभिर्घोररावाभिश्चतुर्दिक्षो समन्विताम्
महाकालेन च समं विपरीतरतातुरां सुखप्रसन्नवदनां स्मेराननसरोरुहां क्रीं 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 ह्रीं ह्रीं ह्रूं ह्रूं दक्षिणे कालिके क्रीं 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 ह्रीं ह्रीं ह्रूं ह्रूं स्वाहा। कराल वदनां घोरां मुक्तकेशं चतुर्भुजां कालिकां दक्षिणां दिव्यां मुण्डमाला विभूषितां सद्यच्छिन्न शिरःखङ्गवामाधोर्वकरां भुजां अभयं वरदं चैव दक्षिणाधोर्वपाणिकां महामेघप्रभां श्यामां तथा चैव दिगम्बरीं कण्ठावसक्तमुण्डालिगलद्रुधिर्चर्चिताम् कर्णावतंसनानीतशवयुग्मभयानकां घोरदंष्ट्राकराल्यास्यां पीनोन्नतपयोधरां शवानां करसङ्घातैः कृतकाञ्चिं हसन्मुखीं श्रीकच्छटागलद्रक्तधारा विस्फुरिताननां घोररावां महारौद्रीं श्मशानालयवासिनीं बालार्कमण्डलाकारलोचनकृतयान्वितां दन्तुरां दक्षिणव्यापी मुक्तालम्बिकचोचयां शवरूपमहादेवहृदयोपरि संस्थितां शिवाभिर्घोररावाभिश्चतुर्दिक्षो समन्वितां महाकालेन च समं विपरीतरतातुरां सुखप्रसन्नवदनां स्मेराननसरोरुहां क्रीं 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 ह्रीं ह्रीं ह्रूं ह्रूं दक्षिणे कालिके क्रीं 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 ह्रीं ह्रीं ह्रूं ह्रूं स्वाहा। कराल वदनां घोरां मुक्तकेशं चतुर्भुजां कालिकां दक्षिणां दिव्यां मुण्डमाला विभूषितां सद्यच्छिन्न शिरःखङ्गवामाधोर्वकराम्बुजां अभयं वरदं चैव दक्षिणाधोर्वपाणिकां महामेघप्रभां श्यामां तथा चैव दिगम्बरीं कण्ठावसक्तमुण्डालिगलद्रुधिर्चर्चिताम् कर्णावतंसनानीतशवयुग्मभयानकां घोरदंष्ट्राकराल्यास्यां पीनोन्नतपयोधरां शवानां करसङ्घातैः कृतकाञ्चिं हसन्मुखीं श्रीकच्छटागलद्रक्तधारा विस्फुरिताननां घोररावां महारौद्रीं श्मशानालयवासिनीं बालार्कमण्डलाकारलोचनकृतयान्वितां दन्तुरां दक्षिणव्यापी मुक्तालम्बिकचोचयां शवरूपमहादेवहृदयोपरि संस्थितां शिवाभिर्घोररावाभिश्चतुर्दिक्षो समन्वितां महाकालेन च समं विपरीतरतातुरां सुखप्रसन्नवदनां स्मेराननसरोरुहां क्रीं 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 ह्रीं ह्रीं ह्रूं ह्रूं दक्षिणे कालिके क्रीं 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 ह्रीं ह्रीं ह्रूं ह्रूं स्वाहा। कराल वदनां घोरां मुक्तकेशं चतुर्भुजां कालिकां दक्षिणां दिव्यां मुण्डमाला विभूषितां सद्यच्छिन्न शिरःखङ्गवामाधोर्वकराम्बुजां अभयं वरदं चैव दक्षिणाधोर्वपाणिकां महामेघप्रभां श्यामां तथा चैव दिगम्बरीं कण्ठावसक्तमुण्डालिगलद्रुधिर्चर्चिताम् कर्णावतंसनानीतशवयुग्मभयानकां घोरदंष्ट्राकराल्यास्यां पीनोन्नतपयोधरां
शवानाम कर संघातैः कृतकाञ्चिं सन्मुखिम् श्रीकच्छटागल द्रक्त धारा विस्फुरिताननाम् घोररावां महारौद्रीं श्मशानालयवासिनीम् बालार्कमण्डलाकार लोचन त्रितयान्विताम् दन्तुरां दक्षिणव्यापी मुक्तालम्बिकचोचयां शवरूप महादेव हृदयोपरि संस्थितां शिवाभिर्घोररावाभिश्चतुर्दिक्षो समन्विताम् महाकालेन च समं विपरीतरतातुरां सुखप्रसन्नवदनां स्मेरानन सरोरुहां क्रीं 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 ह्रीं ह्रीं ह्रूं ह्रूं दक्षिणे कालिके क्रीं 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 ह्रीं ह्रीं ह्रूं ह्रूं स्वाहा। करालवदनां घोरां मुक्तकेशं चतुर्भुजां कालिकां दक्षिणां दिव्यां मुण्डमाला विभूषितां सद्यच्छिन्नशिरःखङ्गवामाधोर्वकराम्बुजाम् अभयं वरदं चैव दक्षिणाधोर्वपाणिकां महामेघप्रभां श्यामां तथा चैव दिगम्बरीं कण्ठावसक्तमुण्डालिकलद्रुधिर्चरचिताम् कर्णावतंसनानीतशवयुग्मभयानकाम् घोरदंश्राकराल्यास्यां पीनोन्नतपयोधराम् शवानाम करसंघातैः कृतकाञ्चिं सन्मुखिम् श्रीकच्छटागलद्रक्तधारा विस्फुरिताननाम् घोररावां महारौद्रीं श्मशानालयवासिनीम् बालार्कमण्डलाकार लोचन त्रितयान्विताम् दन्तुरां दक्षिणव्यापी मुक्तालम्बिकचोचयां शवरूप महादेव हृदयोपरि संस्थितां शिवाभिर्घोररावाभिश्चतुर्दिक्षो समन्विताम् महाकालेन च समं विपरीतरतातुरां सुखप्रसन्नवदनां स्मेरानन सरोरुहां क्रीं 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 ह्रीं ह्रीं ह्रूं ह्रूं दक्षिणे कालिके क्रीं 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 ह्रीं ह्रीं ह्रूं ह्रूं स्वाहा। करालवदनां घोरां मुक्तकेशं चतुर्भुजां कालिकां दक्षिणां दिव्यां मुण्डमाला विभूषितां सद्यच्छिन्नशिरःखङ्गवामाधोर्वकराम्बुजाम् अभयं वरदं चैव दक्षिणाधोर्वपाणिकां महामेघप्रभां श्यामां तथा चैव दिगम्बरीं कण्ठावसक्तमुण्डालिकलद्रुधिर्चरचिताम् कर्णावतंसनानीतशवयुग्मभयानकाम् घोरदंश्राकराल्यास्यां पीनोन्नतपयोधराम् शवानाम करसंघातैः कृतकाञ्चिं सन्मुखिम् श्रीकच्छटागलद्रक्तधारा विस्फुरिताननाम् घोररावां महारौद्रीं श्मशानालयवासिनीम् बालार्कमण्डलाकार लोचन त्रितयान्विताम् दन्तुरां दक्षिणव्यापी मुक्तालम्बिकचोचयां शवरूप महादेव हृदयोपरि संस्थितां शिवाभिर्घोररावाभिश्चतुर्दिक्षो समन्विताम् महाकालेन च समं विपरीतरतातुरां सुखप्रसन्नवदनां स्मेरानन सरोरुहां क्रीं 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 ह्रीं ह्रीं ह्रूं ह्रूं दक्षिणे कालिके क्रीं क्रीं क्रीं